नमस्ते। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः डॉक्टर मारार्जी। प्रधानवार्ताः। स्विट्जर्लैंड राष्ट्रेषु दावोस् लोक आर्थिक संघेषु महाराष्ट्रराज्य सर्वकारः दशसहस्राधिककोटिरूप्यकाणां निक्षेपान् स्वीकरोति। गुजरात राज्ये रिलयन्स् इन्फ्रास्ट्रक्चर जामनगर नगर्यां विश्वस्य बृहत्तम अङ्गीय आधार सुविधां डिजिटल इन्फ्रास्ट्रक्चर स्थापयति। बेंगलूर यशवन्तपुरम कण्णूर रेल यानस्य बोगीनां संख्या वर्धिता। वार्ताः सविस्तरम्। स्विट्जर्लैंड राष्ट्रेषु दावोस् लोक आर्थिक संघेषु आसन्न चर्चासु महाराष्ट्र सर्वकारः दशसहस्राधिककोटिरूप्यकाणां निक्षेपान् स्वीकृत्य प्रथमस्थानम् आगच्छत्। ततःपश्चात् तेलङ्गाना राज्य सर्वकारः अयुतसहस्रकोटिरूप्यकाणां निक्षेपं स्वीकृतवन्तः। इतःपर्यन्तं केरल सर्वकारः किमपि प्रयोजनं साहाय्यं च वित्तसङ्घात् न लभत। लोकवित्तालयात् ऋणरूपेण स्वीकृतानि अर्धसहस्रकोटिरूप्यकाणि व्रीहिकृषेः विकासाय। एतस्मिन् विषयेपि प्रथमपरिगणना कुट्टनाड् देशस्य विकासे भवितव्यमिति कृषिमन्त्री श्री पी प्रसाद महोदयः गुजरात राज्ये रिलयन्स् इन्फ्रास्ट्रक्चर जामनगर नगर्यां विश्वस्य बृहत्तमं डिजिटल इन्फ्रास्ट्रक्चर अङ्गीय आधार सुविधां स्थापयति। अमेरिका राष्ट्रस्य परफ्लक्स नगर आर्टिफिशियल इंटेलिजेंस निर्मित बुद्धि संघः मुख्य निर्वहणाधिकारी सीईओ श्री अरविंद श्रीनिवास दशलक्षं मितानां सांकेतिक विद्यार्थं भारतेषु व्ययं करिष्यतीति न्यवेदयत्। एतदर्थं प्रधानमन्त्रिणं श्री नरेन्द्र मोदी महोदयेन साकं चर्चां च नयतीति स्वयं निवेदितवान्। बेंगलूर यशवन्तपुर कण्णूर रेल यानस्य बोगीनां संख्या वर्धयति इति रेल्वे अधिकारिणः निवेदितवन्तः। बहूनां वातानुकूलबोगीनाम् आवश्यकतायाः आधिक्यं सन्तीति विचार्य एव एतादृशनिर्णयस्य कारणमिति जानाति। प्रमुख व्योमयानसङ्घः गो फास्ट एयरलाइन्स् ऋणाधिक्यात् संघस्य प्रवर्तनं स्थगितम्। अधुना अस्य संघस्य अयुतसहस्रकोटिरूप्यकाणां ऋणबाध्यता अस्ति इति श्रूयते। धन्यवादः।